व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटितरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकाः डॉक्टर राजकुमाराः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। कृण्मेजन्तः इति सूत्रस्य व्याख्यानं साम्प्रतं चलति। पूर्वदिने तत्र अन्तर्जालस्य मध्ये व्यवधानात् पाठः किञ्चित् तत्र अवशिष्टः आसीत्, अतः अद्य तस्मिन् विषये किञ्चित् चिन्तनं भवति। भाष्यकारस्य कथनं वर्तते यत् यद्यपि सन्निपातलक्षणो विधिनिमित्तं तद्विघातस्य इति परिभाषा स्वीकारे अनेकत्र दोषाः अपि सन्ति। एतस्याः परिभाषायाः अनेकानि प्रयोजनानि च वर्तन्ते। तत्र किं करणीयम् इति विषये यदा प्रश्नः तदा भाष्यकारः समादधाति न हि दोषाणां लक्षणमस्ति, तस्मात् यानि एतस्याः परिभाषायाः प्रयोजनानि तदर्थम् एषा परिभाषा कर्तव्या प्रतिविधेयं दोषेषु इति यत् कथनं वर्तते तत्र कश्चन विचारः भवति। दोषाणां लक्षणं न हि अस्ति एतस्य किं तात्पर्यम्? अर्थात् ये दोषाः अत्र सन्ति तेषां दोषाणां यत् चिन्तनं वर्तते तत् आधारेण तत्र परिभाषायाः अत्र व्यवस्थितिः न अस्वीकरणीया। यानि एतस्याः परिभाषायाः प्रयोजनानि सन्ति तानि प्रयोजनानि परिभाषां विना न सिद्धानि भवितुमर्हन्ति इति कृत्वा एतस्याः परिभाषायाः स्वीकृतिः आवश्यकी वर्तते। परिभाषायाः एतस्याः स्वीकारे ये च दोषाः सन्ति तेषां प्रतिविधेयं नाम तेषां मार्जनं करणीयम्। तत्र क्रमशः तेषां दोषाणां परिहारः कैयटः वदति। तत्र प्रथमः दोषः यः अत्र दत्तः वर्तते मुख्यरूपेण यत् तत्र तस्य कथं समाधानं स्यात्। अत्र प्रथमः दोषः वर्तते तस्य दोषो वर्णाश्रयः प्रत्यो वर्णविचालस्य दाक्षिः प्लाक्षिः इत्यत्र दोषः दत्तः। तत्र भगवान् भाष्यकारः स्वयमेव तस्य विचारं कृतवान्। दोषस्य तत्र वारणमपि कृतवान्। न प्रत्ययः सन्निपातलक्षणः। तस्य दूषणसाधकं वाक्यं वर्तते भाष्यकारस्य अंगसंज्ञा तर्हि अनिमित्तं स्यात्। अनया रीत्या अत्र विचारः सञ्जातः, अर्थात् अंगद्वारा अंगसंज्ञा तर्हि अनिमित्तं स्यात्। अतः अत्र प्रत्ययः सन्निपातलक्षणः भवति।
तेन अत्र अकारस्य लोपस्य या प्राप्ति भवति तस्य किं स्यात् एतस्मिन् विषये भाष्यकारः कथयति। अत्र विधान सामर्थ्यात् आंगः वर्ण विचालो भविष्यति इति। अत्र ज्ञापकं भवति किं तत्र कैयटः प्रतिपादयति कष्टाय कर्मणे इत्यत्र चेत् आंगः वर्ण विचालः भविष्यति तदैव एतस्य तात्पर्यं भवितुमर्हेत्। यतो हि कष्टाय इत्यत्रापि सुपि चेति दीर्घः भवति। अत्र तेन अत्र कष्टाय कर्मणे इति सूत्रे यत् कष्टाय इत्यत्र दीर्घः सुपि चेति सूत्रेण संजातः तेन ज्ञायते इयं परिभाषा अनित्या। एवमेव अग्रे तत्र विचारः अभवत् यत् क्रापयति आत्वं पूर्वधे क्रापयति आत्वं पूर्धेर निमित्तं स्यात् क्व क्रापयति इत्यत्र। अत्र क्रिं दिङ् नामणौ इति सूत्रेण अत्र आत्वं भवति। एतस्य समाधानं भाष्यकारः कथयति क्रापयति इत्याकारान्त भक्तः पुङ् न व्यवधायकः। यतो हि अत्र यः पुग् वर्तते सः आकारान्त भक्तः अर्थात् क्रा इति समुदायस्य तत्र आत्वमत्तत्र पुग् भवति। अतः अत्र तस्य लोप विशेषः बाधकः न भविष्यति। अतएव अदीदपत् इत्यत्र लिंगात् ह्रस्वः अपि अत्र भवति। एवमेव तत्र अग्रे दोषः दत्तः वर्तते अदीदिपत् इत्यत्र, तो पुक् ह्रस्वस्य अनिमित्तं स्यात् इति अत्र भाष्यकारः कथयति। तेन अदीदिपत् इत्यत्रात् परिभाषाः अनित्यत्वज्ञापनात् अत्र ह्रस्वः जायते। यतो हि मारण तोषण इत्यादि ज्ञाधातोः मित्वम् उपधा ह्रस्वार्थं शास्ति तज्ज्ञापयति यत् पुकि कृते उपधा ह्रस्वत्वं भवति इति प्रतिपादयति। भाष्य तत्र कैयटः कथसः कैयटः प्रत्यय प्रतिपादयति तत्र नहि जानाते अकृते पुक् ह्रस्वाभाविन्युपधा भवति इति। एवं रूपेण तत्र प्रतिपादनं वर्तते। अनन्तरं तत्र विचारः भवति त्यदाद्याकारष्टाप् विधे अत्र टाप् न स्यात्। एतस्य समाधानं भाष्यकारः कथयति न यासयोः इति ज्ञापकात् अत्र आप भवति अन्यथा यासयोः इति रूपं न स्यात्। तेन ज्ञायते यत् परिभाषा अनित्यत्व स्वीकारात् अत्रापि टाप् भवति। एवं अग्रे यः दोषः दत्तः पपिवान् तस्तिवान् इत्यत्र इड्विधि आकार लोपस्य अनिमित्तं स्यात् इति विषये पपिवान् तस्तिवान् इत्यत्र दोषः दत्तः। तद्विषये भाष्यकारः कथयति वस्वे काचात् घसाम् इति अयं नियमः वर्तते न तु इटः नियमः इटो न तु अपूर्वो यं विधि। अत्र आकारस्य अत्र लोपः भवितुमर्हति। एवमेव तत्र अग्रे मतु विभक्तितात्तत्वं पूर्व निघातस्य इति विषये अग्निमान् वायुमान् परमवाचा परमवाचे इत्यत्र दोषः दत्तः मतु विभक्तितात्तत्वं पूर्व निघातस्य निमित्तं स्यात् इति भाष्यकारः अत्र कथितवान्। तेन एतस्मिन् विषये भाष्यकारः कथयति यत् अग्निमान् इति अनुदात्तं पदमेघवरजम् इति परिभाषा स्वर विषया सन्निपात परिभाषां बाधते। अनया रीत्या अत्रापि तत्र दोषः न भवति। एवं तत्र नदी ह्रस्वत्वं सम्बुद्धिलोपस्य इति विषये यः विचारः सञ्जातः तस्मिन् विषये भाष्यकारः कथयति एं ह्रस्वतीत्रापि उणान् सम्बुद्धेरिति वक्तव्ये ह्रस्व सामर्थ्यात् सन्निपात परिभाषा भावः। इत्थम् अत्रापि समाधानं भाष्यकारः दत्तवान् तत्र कैयटः दत्तवान्।
एतानि सर्वाणि अपि समाधानानि यानि सन्ति तत्र इमां परिभाषाम् अनित्यं स्वीकृत्येव कृतानि सन्ति। अतएव एतस्य तत्र हेतुः वर्तते समाधानस्य प्रतिविधेयं दोषेषु। अर्थात इमां परिभाषां तत्र अनित्यं मत्वा एव तत्र समाधानं भवितुमर्हति। फलतः एतस्याः परिभाषायाः स्वीकारे न कुत्रापि दोषाः, यत्र परिभाषायाः स्वीकारे दोषाः सन्ति तेषां समाधानम् इमां परिभाषाम् अनित्यं स्वीकृत्य कर्तुं शक्यते। एवं रूपेण कश्चन विचारः सञ्जातः। अग्रे सूत्रं वर्तते अव्ययीभावश्च। अर्थात अव्ययीभाव समास संज्ञकः यः समस्तः शब्दः तस्यापि अव्यय संज्ञा भवति इति विचारः जायते। अत्र एतस्य विचारस्य अवसरे सिद्धान्तकौमुद्यामपि सम्यक्तया प्रतिपादनं वर्तते। तत्र अव्ययीभावश्च इति सूत्रं यद् वर्तते तत्सूत्रम् अव्ययीभावसंज्ञकं यत् किमपि पदं वर्तते तस्य अव्ययसंज्ञा भवति। तत्र अधिहरि इति प्रयोगः दत्तः वर्तते सिद्धान्तकौमुद्याम्। अत्र यद्यपि तत्र कश्चन विशिष्टः विचारः तत्र न दत्तः वर्तते, केवलं सामान्य तथा कथनं वर्तते, किन्तु भाष्यकारः अत्रापि वदति समाधानं तस्य विषये विचारमपि विदधाति। तत्र पूर्वं कात्यायनवार्तिकं वर्तते। अव्ययीभावस्य अव्ययत्वे प्रयोजनं लुङ् मुख स्वरोपचाराः इति वदति। अर्थात अव्ययीभावस्य समस्तस्य शब्दस्य अव्ययसंज्ञायाः प्रयोजनं किमस्ति इति प्रथमः प्रश्नः। तत्र भाष्यकारः कथयति लुङ् मुख स्वरोपचाराः। अर्थात लुक् भवति यदा अव्ययसंज्ञा भवति तो अव्ययसंज्ञकात् शब्दात् तत्र विहितः यः सुप्रत्ययः तस्य लुक् भवति अव्यादासुपः इति सूत्रेण। यथा उपाग्नि प्रत्यग्नि अधिहरि तो अव्यादासुपः इति सूत्रेण लुक् भवति। मुखस्वरः उपाग्निमुखः प्रत्यग्निमुखः अत्र नाभ्यदिक् शब्द गो महत् स्थूल मुष्टि पृथुवत्सेभ्यः इत्येष प्रतिषेधः सिद्धो भवति। तथा अनेन प्रतिषेधः जायते। अत्र एतत् यत् सूत्रमस्ति तत्र नाभ्यदिक् शब्द गो महत् इत्यादि सूत्रं किं करोति तावत् विचारयामः। तत्र अत्र वर्तते नाभ्यदिक् एवं तत्र कथयामि। तत्र नाभ्यदिक् शब्द गोमत स्थूल मुष्टि पृथुवत्सेभ्यः अनेन पूर्वपद प्रतिस्वर भवति। अत्र अनेन प्रतिषेधः भवति। यतोहि अव्ययसंज्ञकत्वादि प्रतिषेधः, अन्यथा प्रतिषेधः न स्यात्। अतः अव्ययसंज्ञायाः प्रयोजनं तत्र एतदपि उदाहरणं भवति। तत्र उपाग्निमुखः प्रत्यग्निमुखः इति।
एवं उपचारः। उपचारः इत्यत्र अवपयः कारः उपपयः कामः। तो अत्र पयसः समीपम् इति उपपयः। अत्र अव्ययीभाव समासः। उपपयः करोति या उपपयः काम्यति इति विग्रहे अत्र अण् प्रत्यये सति उपपयः कारः उपपयः कामः इति वर्तते। अत्रापि अव्ययसंज्ञायाः सत्वादेव अतः कृकमि कंस कुंभ पात्र कुशाकर्णी स्वरव्ययस्य इति सूत्रेण अत्र पयः घटकः यः विसर्गः तस्य स्थाने सकारः न भवति। चेत् अव्ययसंज्ञा अत्र न स्यात् तर्हि अत्रापि सकारे कृते सति उपयस्कारः उपयस्कामः इति रूपं स्यात्। उपयः कारः उपयः कामः इति अत्र विसर्गः न स्यात्। अत्र प्रश्नः भवति अव्ययसंज्ञायाः अव्ययीभावस्य अव्ययसंज्ञायाः यानि एतानि प्रयोजनानि कथितानि सन्ति लुग् विषये मुखस्वर विषये उपचार विषये तत्र भाष्यकारः पृच्छति किं पुनः इदं परिगणनम् आहुस्वित् उदाहरणमात्रम्। परिगणनं चेत् तर्हि एतान्येव प्रयोजनानि स्युः। उदाहरणमात्रम् इति स्वीक्रियते तर्हि अन्यान्यपि उदाहरणानि भवितुमर्हन्ति। किम् अत्र वर्तते? भाष्यकारः कथयति परिगणनमित्याह। अत्र परिगणनम् एव वर्तते, अर्थात् अत्रैव अव्ययसंज्ञायाः प्रयोजनं वर्तते अव्ययीभावसंज्ञकस्य। अपि खल्प्याहुः यदन्यदव्ययीभावस्य अव्यकृतं प्राप्नोत् तस्य प्रतिषेधो वक्तव्यः। तर्हि अत्रापि चेत् परिगणनं क्रियते तर्हि यत् अन्यत् अव्ययीभावस्य अव्यकृतं प्राप्नोति, अर्थात् अव्ययीभावं समासम् उद्दिश्य अव्ययसंज्ञायां जातायां यत् किमपि अन्यत् प्राप्नोति तस्यापि प्रतिषेधो वक्तव्यः। तत्र प्रश्नः भवति किं पुनस्तत्, अर्थात् एवं भूतं किं प्राप्नोति यस्य प्रतिषेधः कथनीयः। भाष्यकारः कथयति परांगवद् भावे अव्ययप्रतिषेधश्चोदितः उच्चैरधीयानः नीचैरधीयानम् अत्रापि तत्र स्यात्। यतोहि उच्चैरधीयानः नीचैरधीयानः अत्र उच्चैः इत्यस्य अव्ययसंज्ञा प्राप्नोति तर्हि अत्रापि प्रयोजनं स्यात्। एवं उपाग्न्यधीयान प्रत्यग्निधीयान इत्यत्रापि स्यात्। तो अत्र षष्ठ्यामन्त्रितकारकवचनम् इति अत्र पराङ्गवद् भावः भवति। तो पराङ्गवद् भावः अत्र तत्र स्वीकरणीयः। तदा एवं तत्र अकच् अव्ययग्रहणं क्रियते उच्चकैः नीचकैः इत्येवम् अर्थम्। तत्र उपाग्निकं प्रत्यग्निकम् अत्रापि तत्र अव्ययसंज्ञायाः विषयः स्यात् चेत् अत्र क्रियते। चेत् उच्चकैरधीयानः नीचकैरधीयानः इत्यत्रापि अव्ययसंज्ञा चेत् न स्यात् तर्हि अत्र अकच् प्रत्ययः न स्यात्। अत्र तर्हि एवं उपाग्निकं प्रत्यग्निकम् अत्रापि अव्ययसंज्ञा स्यात्। तत्रोच्यते अग्रे तत्र दोषः दीयते मूमि अव्ययप्रतिषेधश्चोद्यते दोषाम् अन्यामः दिवामन्यः रात्रिः इत्येवम् अर्थम्। सह्यः प्राप्नोति उपकुंभं मन्यः उपमणिकं मन्यः। अर्थात यत्र खच् प्रत्ययः प्राप्नोति आत्मानम् उपकुंभं मन्यते इति उपकुंभं मन्यः, आत्मानम् उपमणिकं मन्यते इति उपमणिकं मन्यः। तो अत्रापि मुम् स्यात्। मुयि अव्ययः प्रतिषेधः कथितः वर्तते
दोषाम अन्यम अहः दिवामन्या रात्रिः इत्येवमर्थम् एतस्य विचारः करणीयः। अत्रापि दोषः परिगणनायाः सत्त्वे एतेषां तत्र प्रयोजनं तत्र ग्रहणं न स्यात्। अग्रे भाष्यकारः पुनः अपि एकं दोषं ददाति। अस्य चौ अव्यप्रतिशेषश्चोद्यते दोषाभूतम् अहः दिवा भूता रात्रिः। अत्रापि तत्र अव्ययसंज्ञायाः प्रयोजनं वर्तते। तो यथा अत्र तत्र असचो इत्यनेन आत्मं भवति, स इह प्राप्नोतु कुम्भीभूतम् उपमणिकीभूतम्। अत्र च्वी न स्यात्, आत्मं स्यात्। तो एवं तत्र परिगणने कृते अत्रापि दोषाः सन्ति, तेषां समाधानं कथं स्यात्? यदि परिगणनं क्रियते नार्थः अव्ययीभावस्य अव्ययसंज्ञायाः, तत्र परिगणने नैव स्यात्। अव्ययीभावस्य अव्ययसंज्ञाकरणस्य किमपि प्रयोजनं न सिद्ध्येत्। कथं यानि अव्ययीभावस्य अव्ययत्वे प्रयोजनानि? तर्हि प्रश्नः भवति, अत्र यानि यदा एतस्य सूत्रस्य प्रत्याख्यानं क्रियते तर्हि यानि अव्ययीभावस्य अव्ययत्वे प्रयोजनानि तेषां सिद्धिः कथं स्यात्? तदा उच्यते नैतानि सन्ति। यावत् तावत् उच्यते लुग् इति, अर्थात् अव्यय संज्ञायाः सत्त्वात् अव्ययत्र लुग् भवति। तत्र भाष्यकारः एतस्य समाधानं कथयति। एतस्य सूत्रस्य प्रयोजनम् एतद् नास्ति। कथं लुग् स्यात्? तर्हि आचार्यप्रवृत्तिर्ज्ञापयति भवति अव्ययभावः लुग् यदयं नाव्ययीभावात् इति प्रतिषेधं शास्ति। अर्थात अत्र लुकः प्रतिषेधं शास्ति अव्ययीभावात् तो पंचम्या अदन्तात् अव्ययीभावात् शुभ लुक् न भवति, तत्र आम भवति। अत्र यत् प्रतिषेधं शास्ति सूत्रकारः तेन ज्ञायते यत् एतस्य अव्ययीभाव संज्ञा भवति। ज्ञायते अत्र लुक् भवति, तस्य निषेध प्राप्तो सत्यां निषेधः। अत्र निषेध सामर्थ्यादेव तत्र लुक् भविष्यति। तस्य कृते अव्ययभाव अव्ययीभाव तत्र अव्ययसंज्ञायाः प्रयोजनं न भवितुमर्हति। यथा उपचारः इत्यत्र विषये यः दोषः दत्तः, तो अनुत्तरपदस्थस्य इति तत्र वर्तते। यदा उत्तरपदस्थः भवति तदैव अयं दोषः। अत्र तु यतो हि अनुत्तरपदस्थस्य तत्र अनुवर्तते, अतः तत्रापि दोषः नास्ति। केवलम् एकमेव प्रयोजनं वर्तते, मुखस्वरः इति एकं प्रयोजनं। तो केवलम् एकस्य प्रयोजनस्य सिद्धये तो सूत्रारम्भस्य किमपि फलं न भवति। तेन अत्र ज्ञायते एतस्य सूत्रस्य आवश्यकता एव नास्ति। अव्ययीभावानां तत्र अव्ययसंज्ञा विधानाय अव्ययीभावस्य सूत्रं इस सूत्रस्य प्रयोजनं न वर्तते। यदि एतावत् प्रयोजनं स्यात् तत्रैव अयं ब्रूयात् नाव्ययादव्ययीभावाच्च। अर्थात एतत् सूत्रस्य प्रयोजनं स्यात् तो न अव्ययात् अव्ययीभावाच्च इति सूत्रम्। तेन ज्ञायते एतत् सूत्रम् आवश्यकं नास्ति, अर्थात एतत् सूत्रं प्रत्याख्यायते इत्यर्थः। अत्र विचारः भवति यत् भाष्यकारः यथा कथयति नाव्ययीभावदतुं तो पंचम्याः इति सूत्रस्य सत्त्वात् सूत्रनिषेध सामर्थ्यादेव अत्र अव्ययीभावात् लुकः प्राप्तिर्भवति, तस्य निषेधं विदधाति इदं सूत्रम्। अत्र सामर्थ्याश्रयणं यत् वर्तते तेन अव्ययीभावदतुं तो पंचम्याः इति सूत्रस्य या व्यवस्था वर्तते
यत् अदन्तात् अव्ययभावात् सुपः न लुक् तस्य पंचमी विना अमादेशस्य स्यात् इति तत्र विचारः वर्तते। अत्र अव्ययभावात् सुपः लुक् न भवति, तत्र अव्ययभावात् सुपः लुकः निषेधः, तेन ज्ञायते अव्ययभावात् सुपः लुक् भवति। कथं? सामर्थ्यात्। अत्र सामर्थ्य कल्पनम उचितम वा न वा उचितम इति तावत् विचारणीयं वर्तते। वस्तुतः सामर्थ्यात् लुक् विधानं न भवति। कथं? यतो हि शास्त्रे यानि कार्याणि सन्ति तानि केनापि शास्त्रेणैव तानि कार्याणि विधीयन्ते। सामान्येन अव्ययीभाव संज्ञकात् शब्दात् विहितः यः सुप् तस्य लुक् अव्यादासुपः इति सूत्रम् अतिरिच्य न केनापि सूत्रेण कर्तुं शक्यते। तेन लुक् विधानार्थम् एतस्य अव्ययीभाव संज्ञकस्य शब्दस्य अव्यय संज्ञा आवश्यकी भवति, अनेन प्रतीयते। अतः तदर्थम एतत् सूत्रं कर्तव्यमेव। अत्र उपचारः विषये यत् अनुत्तरपदस्थस्य इति यत् अत्र भवति, यदुक्तं वर्तते उपचारः विषये, यतो हि तत्र सूत्रं यद् वर्तते नाव्यदिक् शब्द गोमत स्थूल मुष्टि अने तत्र उपपयः कारः उपपयः कामः इत्यत्र, अतः क्रीकमि कंस कुंभ पात्र कुशाकर्णी श्वन अव्ययस्य इति सूत्र विषये कथनं वर्तते यत् एतस्मिन् सूत्रे अनुत्तर पदस्थस्य इत्यस्य आवृत्तिर्भवति। तत्र अनुवृत्ति तस्य भवति न वा भवति एतस्मिन् विषयेपि चिन्तनं करणीयं वर्तते। यतो हि तत्र एतत् सूत्रं षष्ठाध्यायस्य द्वितीयपादस्य वर्तते। तत्र तस्मिन् सूत्रे तत्र किमस्ति तावद् विचार्यते। सूत्रमस्ति नाभ्य दिक् गोमत स्थूल मुष्टि पृथुवत्सेभ्यः। इतः पूर्वं यद्यपि अनुत्तरपदस्थस्य इति तत्र तादृशं स्वरूपं कुत्रापि पूर्वसूत्रेषु नास्ति येन तस्य अनुवृत्तिरत्र स्यात्, तथापि भाष्यकारः तथा मन्यते यत् अनुत्तरपदस्थस्य इत्यस्य तत्र अनुवृत्तिरायाति। तेन ज्ञायते यत् अनुवृत्त्यपेक्षया एतस्य सूत्रस्य स्वीकारः एव आवश्यकः प्रतीयते। फलतः यानि प्रयोजनानि एतस्य कथितानि सन्ति तेषां समेषां ग्रहणं करणीयम्। किन्तु तत्र चिन्ता भवति यत् परिगणनम् एतस्य न स्वीकरणीयम्। तात्पर्यं किं वर्तते? यत्र कुत्रापि यानि यानि उदाहरणानि एतस्य सूत्रस्य दत्तानि सन्ति तेषां समेषां समाधानम् अत्र परिगणनं
मत्वा एव तत्र भाष्यकारः एतस्य प्रत्याख्यानं विदधाति, तेन ज्ञायते एतस्य परिगणनमत्र नास्ति। अतएव भाष्यकारः कथयति यदि परिगणनं क्रियते नार्थोऽव्ययीभावस्य अव्ययसंज्ञया। अनेन किं सूच्यते? यत् इदं परिगणनं नास्ति, अपि तु उदाहरणमात्रं वर्तते। तेन यानि यानि उदाहरणानि एतस्य सूत्रस्य सम्भवन्ति, सर्वेषु उदाहरणविषयेषु एतस्य सूत्रस्य प्रवृत्तिर्जायते, अतः कुत्रापि दोषः न भवति। अतएव भाष्यकारः यदि परिगणनं क्रियते एवं रूपेण व्यवहारं विदधाति, तेन ज्ञायते एतत् परिगणनं नास्ति इत्यर्थः। इत्थम् एतस्य सूत्रस्य प्रत्याख्यानं यद् वर्तते तत् परिगणनं मत्वैव वर्तते। वस्तुतः सामान्येन यदा उदाहरणं मन्यते तदा दोषः न भवति। उदाहरणानां तत्र साधना एव सूत्रम् आवश्यकं भवति इति। अतएव अग्रे सूत्रं वर्तते शी सर्वनामस्थानम्। शी इत्यस्य सर्वनामस्थान संज्ञा भवति। अनन्तरं सुडन् अपुंसकत् इति सूत्रं वर्तते। अनुपुंसकस्य तत्र षुडः सर्वनामस्थान संज्ञा भवति इत्यर्थः। अत्र वार्तिककारः किमपि चिन्तयति, सः प्रतिपादयति यत् शी सर्वनामस्थानं सुडनपुंसकस्य इति चेत् जसि शी प्रतिषेधः। था शी सर्वनामस्थानं सुडनपुंसकस्य इति चेत् जसि शी प्रतिषेधः प्राप्नोति, कुण्डानि तिष्ठन्ति, वनानि तिष्ठन्ति। अत्र कथं तत्र निषेधः सिद्धे प्रतिषेधः भवति? यतोहि अत्र सुडनपुंसकस्य इति सूत्रेणैव तत्र सर्वनामस्थान संज्ञा सुडनपुंसकस्य इति सूत्रेण स्यात्। फलतः जसः स्थाने विहिता यः शी तस्य सुडनपुंसक इति सूत्रेण तत्र सर्वनामस्थान संज्ञा न भवति इति कथनं वर्तते। शी सर्वनामस्थानं सुडनपुंसकस्य इति चेत् जसि शी प्रतिषेधः प्राप्नोति, तेन कुण्डानि तिष्ठन्ति, वनानि तिष्ठन्ति अत्र न स्यात्। किन्तु यदा सुट् स्त्री पुंसयोः इत्यस्मिन् न्यासे न दोषः इति कैयटः प्रतिपादयति। अपरः दोषः अत्र दीयते भाष्यकारेण, असमर्थ समासश्चायं द्रष्टव्यः अनपुंसकस्य इति। न इति नयः नपुंसकेन सामर्थ्यम्। अर्थात न इत्यस्य नयः नपुंसकेन सामर्थ्यं केन तर्हि भवति न भवति नपुंसकस्य, अर्थात नपुंसकस्य न भवति इति एवं रूपेण तत्र तात्पर्यं वर्तते। यः नपुंसकः नपुंसकलिङ्गः यः शब्दः वर्तते तस्मात् विहिता यः जश् तस्य सर्वनामस्थान संज्ञा न भवति। तो अतः अत्र अनपुंसकस्य इत्यत्र असमर्थ समासः। समर्थ समासः कथं वर्तते? यतोहि पर्युदासे एव समर्थ समासः। यदा नय तत्र प्रसज्य प्रतिषेधार्थकः भवति तर्हि तत्र विचारः न भवति। अतः प्रदीपकारः प्रतिपादयति प्रसज्य प्रतिषेधाश्रयेण पूर्वपक्षः पर्युदाशाश्रयेण सिद्धान्तः। अनया रीत्या अत्र विचारः भवति। तत्र भाष्यकारः पुनः अपि एतस्य समाधानं विदधाति
यत्तावदुच्यते शी सर्वनामस्थानं षूडनपुंसकत् इति चेज्जसि शी प्रतिषेधः इति तन् उक्तं तद् उचितं नास्ति, न अप्रतिषेधः। अर्थात न अयं प्रसज्य प्रतिषेधः नपुंसकस्य न इति, अर्थात अत्र प्रसज्य प्रतिषेधः नास्ति। किं तर्हि परिउदासः अयं यद अन्यत नपुंसकात्, अर्थात नपुंसकात् यद अन्यत तस्यैव सर्वनाम संज्ञा सुडनपुंसकस्य इति सूत्रेण भवति। नपुंसके न व्यापार, अर्थात नपुंसके एतेन सूत्रेण तत् सर्वनाम संज्ञा न भवति। तो यदि केनचित् प्राप्नोति तेन भविष्यति, यदि केनचित् अन्येन सूत्रेण प्राप्नोति तद् भविष्यति। तो यस्मात् नपुंसकात् यः जश् प्रत्ययः विहितः तस्य स्थाने विहितः यः शी तेन सर्वनाम संज्ञा भवति, तस्य निषेधं सुडनपुंसकस्य इति सूत्रं करोति। अतएव परिउदासः मन्यते चेत् तत्र सुडनपुंसके इत्यत्र नपुंसक इत्यत्र प्रसज्य प्रतिषेधः स्वीक्रियते, तदा तु नपुंसक लिंगे शी स्थाने यः जस् वर्तते तस्य स्थाने विहितः यः शी तस्य सर्वनाम संज्ञा न स्यात्, नपुंसकस्य न भवति इति रीत्या। किन्तु यदा प्रसज्य प्रतिषेधः न स्वीक्रियते, परिउदासः स्वीक्रियते, यत् अन्यत् नपुंसकात् तस्य सर्वनाम संज्ञा भवति सुडनपुंसके सूत्रेण। फलतः यदि केनचित् अन्येन सूत्रेण प्राप्नोति तर्हि सा सर्वनाम संज्ञा भवितुमर्हति, तस्य निषेधम् इदं सूत्रं विदधाति। अपरमपि समाधानं भवति अप्राप्तेर्वा अथवा अनन्तरा या प्राप्ति स निषेध्यते, उतेतत् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा पूर्वा प्राप्ति अप्रतिषिद्धा तया भविष्यति। तो पूर्वा प्राप्ति अप्रतिषिद्धा अर्थात शीर सर्वनामस्थानम् इति सूत्रेण या प्राप्तिर्भवति तस्य प्रतिषेधः नास्ति, अतः तत्र संज्ञा तत्र भवितुम् अर्हति। ननु चेयं प्राप्ति पूर्वां प्राप्तिं बाधते, अत्र आक्षेपः भवति, अर्थात् पूर्वसूत्रेण या प्राप्ति भवति तां पूर्वां प्राप्तिम् एतत् सूत्रं बाधते, तेन जशास्थाने विहिता या शीत सर्वनाम संज्ञा न भविष्यति इति प्रश्नः भवितुम् अर्हति। तदा उच्यते अपवाद विषय परिहारेण अस्याः प्रवर्तनात्, अर्थात नो सहते प्रतिषिद्धा सती पूर्वां बाधित, तो प्रतिषिद्धा सती संज्ञा पूर्वां बाधितुं नोत्सहते, यतो हि सुडनपुंसकस्य इति यत् सूत्रं वर्तते तत्सूत्रं शी सर्वनामस्थान इति सूत्रेण प्राप्तस्य सर्वनाम संज्ञायाः निषेधं न विदधाति, अपितु अपवाद विषये परिहारेण अस्याः प्रवर्तनात्, अपवाद विषय तथा भवति, यतो हि सुडनपुंसकस्य इति सूत्रम् अवादत्वात् प्रवाद्य शी सर्वनामस्थान इति सूत्रेण जसः स्थाने विहिता यः शी तस्य सर्वनाम संज्ञा विदधाति, अतः अत्र दोषः न जायते इत्यर्थः इति भाष्यकारः समाधानं कृतवान्। अग्रे तत्र विचारः भवति यदपि उच्यते असमर्थ समासचायं द्रष्टव्यः इति यद्यपि वक्तव्यः अथवा एतर्हि बहूनि प्रयोजनानि, तो असमर्थ समासश्चायं द्रष्टव्यः इति, अर्थात असमर्थ समासः अत्र स्वीक्रियते, तत् करणीयं वा न करणीयं वा, तो तत् यद्यपि वक्तव्यः अथवा एतर्हि बहूनि प्रयोजनानि, एतत् अयं वक्तव्यः अर्थात असमर्थ समासः तत्र स्वीकरणीयः वा अथवा तत्र एतस्य बहूनि प्रयोजनानि सन्ति तदर्थं कर्तव्यः, तदा उच्यते सन्ति प्रयोजनानि। असूर्यं पश्यानि मुखानि अपुनर्गेयाः श्लोकाः अश्राद्धभोजी ब्राह्मणः, एतेषु स्थलेषु असमर्थ समासः स्वीक्रियते।
तो यत्र असमर्थ समासस्य स्वीकारं विना प्रयोजनानां सिद्धिर्न भवति तेषां विषये असमर्थ समासः स्वीक्रियते। यथा असूर्यं पश्यानि मुखानि अपुनर्गेय श्लोका श्राद्धभोजी ब्राह्मणा। किंतु यत्र असमर्थ समासं समास स्वीकारः आवश्यकः नास्ति, समर्थ समास स्वीकारेणैव कार्यं सिद्ध्यति, तत्र असमर्थ समास स्वीकारस्य आवश्यकता नास्ति इति कृत्वा अनपुंसक सुडनपुंसक अनपुंसकस्य इति स्थले अत्र समर्थ समासः अर्थात् पर्युदासः एव स्वीकरणीयः, असमर्थ समासः न स्वीकरणीयः इति भाष्यकारः सम्यक् वदति। इत्थम् एतस्य सूत्रस्य यद् व्याख्यानं तेन व्याख्यानेन किं सिद्धं तत्र एतदेव सिद्धं। सुडनपुंसकस्य इति सूत्रे अनुपुंसकस्य इत्यत्र समर्थ समासः तत्र नय पर्युदासार्थे वर्तते, न तु प्रसज्य प्रतिषेधे। अतः अत्र समर्थ समासः भवति, असमर्थ समासः न भवति। तेन श्रीश्रवणावस्थानम् इति सूत्रेण जसः स्थाने विहितः या जसः इत्यस्य विहिता या सर्वनास्थान संज्ञा तस्य निषेधः सुडनपुंसक सूत्रेण न भवितुमर्हति। किंतु यत्र कुत्रापि तस्याः असमर्थ समासस्य प्रयोजनं वर्तते तत्र असमर्थ समासः भवति इति अनेन सिद्धम्। तो इत्थं विचारः एतस्य सञ्जातः। अपरं सूत्रं वर्तते नवेति विभाषा। नवेति विभाषा इति विषये सिद्धांत कौमुद्याम् अपि विचारः सञ्जातः। तत्र परिभाषा प्रकरणे न संज्ञा प्रकरणे इदं सूत्रं वर्तते निषेध विकल्पयोर विभाषा संज्ञा स्यात्। अत्र विभाषा शब्दः वेदेपि तथा दृष्टः वर्तते, तस्मात् हेतोः अत्रापि तत्र विचारः सञ्जातः। यद्यपि मेध्या पशुरनड्वान् विभाषितः इत्यादि याज्ञिक प्रयोगे विभाषा शब्दः केवलं विकल्प विषये एव दृष्टः वर्तते, किन्तु एतस्मिन् व्याकरणशास्त्रे निषेधो विकल्पश्च इति द्वयं मिलितं विभाषा पदार्थ इति बोधयितुम् एतत् सूत्रम् आरभ्यते। यदा इति शब्दस्य प्रयोगः अत्र न स्यात् न वा इति, तदा स्वरूपं शब्दस्य शब्दसंज्ञा इति सूत्रेण न वा इति शब्दयोरेव तत्र विभाषा संज्ञा स्यात्। तेन किं स्यात् विभाषाश्वे इत्यत्र अत्र नवा शब्दौ आदेशौ स्यात् इति करणेन तत्र दोषः न भवति। यतोहि इति शब्दः अत्र नवा इत्यत्र न च वा च इति द्वन्द्वः, अत्र द्वन्द्वसमासः, अनन्तरम् अव्ययत्वात् सुब्लुक् भवति, अनन्तरम् इति शब्दः द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकमपि सम्बध्यते इति रीत्या न इति वा इति विभाषा संज्ञको भवतः। तेन न इत्यस्यापि विभाषा संज्ञा भवति, वा इत्यस्य विभाषा संज्ञा भवति। अतएव तत्र वृत्तिकारः निषेध विकल्पयोर विभाषा संज्ञा स्यात् एवं तत्र वृत्तिम् एतस्य कृतवान्। अर्थात उभयोः विभाषा संज्ञा भवति इति विचारः। अत्र विभाषा विषये कीदृशः विचारः अत्र भाष्ये आगतः इति तावत् विचारणीयं वर्तते। नवेति विभाषायाम् अर्थ संज्ञाकरणम्, अर्थात अत्र अर्थस्य संज्ञा भवति, शब्दस्य संज्ञा न भवति इत्यर्थः। नवा इति विभाषायाम् अर्थस्य संज्ञा कर्तव्या, नवा शब्दस्य यः अर्थः तस्य संज्ञा भवति इति वक्तव्यम्। अर्थात अत्र एकः वाक्यविशेषः पृथक्तया कार्यः, यत्र नवा शब्दस्य यः अर्थः तस्य संज्ञा भवति इति वक्तव्यम्।
तत्र प्रश्नः भवति, अर्थस्य संज्ञाकरणस्य किं प्रयोजनं वर्तते? तदा भाष्यकारः प्रतिपादयति, शब्दसंज्ञायां हि अर्थः संप्रत्ययो यथान्यत्र, शब्दसंज्ञायां सत्याम् अर्थस्य असंप्रत्ययः स्यात् यथा अन्यत्र। यदा शब्दस्य संज्ञा भवति तत्र शब्दः एव गृह्यते, अर्थस्य ग्रहणं न भवति इत्यर्थः, अतः अर्थस्य ज्ञानं न स्यात्। अन्यत्रापि तथा दृश्यते, अन्यत्रापि शब्दसंज्ञायां शब्दसंप्रत्ययो भवति नार्थस्य, अर्थात् सूत्रेषु दृश्यते यत्र कुत्रापि शब्दस्य संज्ञा भवति, अतएव संरूपं शब्दस्य शब्दसंज्ञा इति सूत्रेण केवलं शब्दस्यैव संज्ञा जायते, अर्थस्य संज्ञा न भवति। क्वन्यत्र? यथा दाधा घ्वदा, दा रूपस्य धा रूपस्य घू संज्ञा भवति दापं विना इति सूत्रं वर्तते। केवलं दा इति रूपं यस्य धातुः वर्तते, धा इति रूपं यस्य धातुः वर्तते, तस्य घू संज्ञा भवति। अत्र दानार्थकस्य, दानार्थकानां धातूनां धारणार्थकानां धातूनां चेत् स्यात्, तर्हि अत्र ध्रीधारणे इत्यस्यापि धातोरपि घू संज्ञा स्यात्, द्रिविदारणे इत्यस्यापि धातोः घू संज्ञा स्यात्, तेन शब्दस्यैव संज्ञा भवति, अर्थस्य संज्ञा न भवति, अनेन प्रतीयते। एवं तरप् तम्पौ घः इत्यस्मिन् सूत्रेपि तरप् इति आनुपूर्विकस्य तमप् इति आनुपूर्विकस्यैव शब्दस्य घोः संज्ञा भवति। तो घू ग्रहणेषु घ ग्रहणेषु शब्दस्य संप्रत्ययो भवति, अर्थस्य संप्रत्ययो न भवति इति भाष्यकारः प्रतिपादयति। तेन अत्र एतद् वाक्यं स्वीकरणीयमेव नमेति विभाषायाम् अर्थसंज्ञाकरणमिति। भाष्यकारः अतएव प्रश्नं करोति, तत्तर्हि वक्तव्यम्, अर्थात् एतद् वाक्यं पृथक्ता स्वीकरणीयमेव। भाष्यकारः कथयति न वक्तव्यम्। तर्हि कथं? तत्र न वा इति शब्देन अर्थयोः ग्रहणं भविष्यति, शब्दयोः ग्रहणं न भविष्यति। तदा उच्यते इति करणः अर्थनिर्देशार्थः, इति करणोऽर्थनिर्देशार्थः। सूत्रे इति करणं वर्तते, न वा इति विभाषा, अत्र इति शब्दः वर्तते। तो इति करणः क्रियते, सः अर्थनिर्देशार्थो भविष्यति, अर्थात् न इति वा इति। अनेन इति करणात्, इति करणस्य प्रयोजनं किं वर्तते? यत् न वा शब्दाभ्यां तत्र निषेध विकल्पौ अर्थौ गृह्येते, न तु शब्दस्वरूपौ, तत्र शब्दस्वरूपे इति करणात् ज्ञायते इति भाष्यकारः प्रतिपादयति। इति करणः क्रियते, सोऽर्थ निर्देशार्थो भविष्यति। तत्र प्रश्नः भवति, किं गतम् एतत् इति न? आहुषि शब्दाधिक्यात् अर्थाधिक्यम्, अर्थात् इति करणेन किम् अर्थस्य ज्ञानं स्वयमेव भविष्यति? आहुषि शब्दाधिक्यात् अर्थाधिक्यम्, शब्दापेक्षया अर्थस्य आधिक्यं वर्तते। कथम् एतस्य ज्ञानं स्यात् केवलम् इति करणमात्रेणैव? भाष्यकारः समादधाति गतम् इत्याह, अर्थात् इति करणेनैव एतस्य ज्ञानं स्यात्, यदि न वा शब्दाभ्यां शब्दयोर्ग्रहणं न भवति, अतु तयोः अर्थयोर्ग्रहणं भवति इति। कुतः? कथं ज्ञायते? तत्र ज्ञानस्य तत्र हेतुः कः? भाष्यकारः समादधाति लोकतः, लोकतः एतस्य ज्ञानं भवति। कथं? तद्यथा गौरित्ययमाह, अत्र गो शब्दात् इति करणः प्रयुज्यमानः गो शब्दं स्वस्मात् पदार्थात् प्रत्यावयति। तत् गौरित्ययम् आह इत्युच्यते। लोके तावत् सामान्येन शब्दस्य प्रयोग अर्थस्य ग्रहणं भवति। गौर गच्छति, रमेशः आगच्छति एव रूपेण, किन्तु अत्र गौः इत्ययम् आह इत्युच्यते।
अत्र इति करणात् अर्थस्य निषेधः भवति, शब्दस्य ग्रहणं भवति। शब्दशास्त्रे शब्दस्य प्राधान्यं वर्तते, अर्थस्य अप्राधान्यं वर्तते। तेन इति करणात् शब्दस्यैव लाभः, अर्थस्यैव लाभः स्यात्, शब्दस्य निषेधः स्यात्। लोके भिन्ना गतिः वर्तते। लोके तावत् शब्देन अर्थस्य ग्रहणं भवति, शब्दप्रयोगेण। शब्दस्य ग्रहणं तत्र अप्राधान्येन भवति, अर्थस्य ग्रहणं प्राधान्येन भवति। तेन इति करणात् लोके इति करणेन शब्दस्य ग्रहणं भवति। अतएव भाष्यकारः प्रतिपादयति यथा गौरित्यामाह इति गोशब्दात् इति करणः प्रयुज्यमानः गोशब्दं स्वस्मात् पदार्थात्